सदाशिवसमारंभः श्रीगणेशाय नमः. ओम भद्रकर्णे विष्णुशाय देवाः भद्रपक्षमाक्षभिर्यजत्राः स्थिररङ्गेष्टुष्टुं यशं देवतं यताहु. ओम स्वस्ति न इंद्र वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रो अरिष्णेमिः स्वस्ति नो बृहस्पति ददातु. ओम शांती शांती शांती. अथ श्री गणपते व्याख्यास्यामः. ओम नमस्ते गणपते. त्वमेव प्रत्यक्षं तत्त्वमसि. त्वमेव केवलं कर्तासि. त्वमेव केवलं धर्तासि. त्वमेव केवलं भर्तासि. त्वमेव सर्वखल्विदं ब्रह्मासि. त्वं साक्षात् मासि नित्यं. सत्यं वच्मि सत्यं वच्मि. अवतो माम अवक्तारम् अवक्षोत्रारम् अवधातारम् अवधातारम् अवाणुवाचशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोरातात् अवधरातात् सर्वतो मां पाहि पाहि सन्मन्तात्. त्वं वाड्वयस्य चिन्मयः. त्वम् आनन्दमय स्वब्रह्मामयः. त्वं सच्चिदानन्द द्वितीयोऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वजगदिदं तत्त्वजायते. सर्वजगदिदं तत्त्वसिष्ठति. सर्वजगदिदं तैलिमिष्यति. सर्वजगदिदं तैः प्रतीति. त्वं भूमिरापो नलो नीलो नभः. त्वं चत्वारि वाक्पदानि. त्वं गुणत्रयातीतः. त्वं वस्त्रत्रयातीतः. त्वं देहत्रयातीतः. त्वं कालत्रयातीतः. त्वं मूलाधारो सुतति नित्यं. त्वं शक्तित्रयात्मकः. त्वं योगिनध्यान्ति नित्यं. त्वं ब्रह्मा. त्वं विष्णुस्तं. त्वं रुद्रस्तं. त्वं इन्द्रस्तं. त्वं अग्निस्तं. त्वं वायुस्तं. सूर्यस्तं. चन्द्रमास्तं. ब्रह्मा भूर्भुवः स्वं गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरः अरुणस्वारः वर्धनन्तरः अर्धेन्सुतं तारणरुद्रम्. एतत् मनुष्यरूपम्. अकारो पूर्वरूपम्. अकारो मध्यरूपम्. अनुस्वार शान्तिरूपं. विद्युतरूपं. नाथसन्धानं. सहिता सन्धि सैषा गणेश विद्या गणकृषि निश्चितगात्री छन्दः गणपतिर्देवता. ओम गं गणपतये नमः. एकदन्ता विद्महे वक्रतुण्डा धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुरस्थं पार्श्वमकुशधारिणं मृदुं च वरदं हस्ते बिभ्राणं शब्दजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धाणुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवजगत्कारणम् अविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परं एवं ध्यान्ति यो नित्यस योगी योगिनावरणं व्राततये नमः गणपतये नमः. गणपतये नमस्ते स्थूलमुद्रे ग्रन्थाय निर्विघ्नाशिनि सुताय श्रीवर्धमूर्तये नमो नमः. एतद् अतरुषु योधिते सर्वं ब्रह्मभुवाय कल्पते स सर्वतो सुखमेधते स सर्वविघ्न बाधते स पञ्चमहापापात् प्रमुच्यते. सायमादिनो दुष्कृत पापनाशयति. प्रातर्मादिनो रात्रिकृतं पापनाशयति. सायं प्रातः प्रयोजनान् अपापो भवति. सर्वत्र दैहिग्नो पविघ्नो भवति. धर्मार्थकाममोक्षं च विदधति. इदमतरुषक्षमशशायनो देयमयोति. महासारथि स पापीयान् भवति. सहस्रवर्तनात् ये कामोदिते तन्नेन साधयेत्. आनन्दगणपति विष्टिति स वाग्मी भवति. चतुर्थ्या मनसंजप्ति स विद्यावान् भवति. इत्यर्थे वर्णवाक्यं ब्रह्माद्यावरण विद्यातनविधि कदाचिनिति. यो दुरापुररचति स वैश्वणोपमो भवति. यो राजयति स यशस्वान् भवति. स मेधावान् भवति. यो मोदकसहस्रेण स वाञ्छितफलं वाप्नोति. स यः साज्य स विरोधति. ससर्लोक्ते अष्टौ ब्राह्मणान् समग्राहित्वा सूर्यवर्चस्वी भवति. सूर्यग्रहे मानद्या प्रतिमासनुतो वाचत्वा सिद्धमन्त्रो भवति. महाविघ्नात् प्रमुच्यते. महादोषात् प्रमुच्यते. महापापात् प्रमुच्यते. ससर्विद् भवति. यः एव वेद इति उपनिषदः. ओम स नावतो स नो भुनक्तु सह वीर्ये करवावहे. तेजस्विनानामधिमस्तु मा विद्विषावहे. ओम भद्रकर्णे विष्णुशाय देवाः भद्रपक्षमाक्षभिर्यजत्राः श्रीरङ्गेष्टुष्टुनुभिः विषं देवहितं यदाहु. ओम स्वस्ति न इंद्रो वृत्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नक्षत्रो अरिष्णेमिः स्वस्ति नो बृहस्पति ददातु. ओम शांति शांति शांति.